त्वं स्वाहा त्वं सुधा त्वं हि वषट्कार शरात्मिका सुधातमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुर्चर्चा विशेषतः। त्वमेव सा त्वं सावित्री त्वं देवी जननी परा त्वेव धर्यात् सर्वं त्वेतत् सृज्यते जगत् त्वेतत् पाल्यते देवी त्वमेतस्यन्ते स सर्वदा। विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदस्य जगदमये। महाविद्या महामाया महामेधा महाश्रुतिः महामोहा च भवति महादेवी महाशूरी। प्रकृतिस्त्वं हि सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रि स दारुणा। त्वं श्रीस्तुमेश्वरी त्वं हि श्रीस्त्वं बुद्धिबोधलक्षणा लज्जापुटिस्त्वथा तुष्टिस्त्वं शान्तिः शान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापि निरणभूषण्डी परिघायुधा। सौम्या सौम्ये तराशेषे सौम्या भस्तु अतिसुन्दरी परापरणां परमा तुमेव परमेश्वरी।